श्रीगणेशाय नमः श्रीगुरुभ्यो श्री नमः अथ महर्षि पतञ्जलिप्रणीतं योगदर्शनम् अथ प्रथमः पादः अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुस्वरूपेऽवस्थानम् वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टा क्लिष्टाः प्रमाणविपर्यय विकल्पनिद्रा स्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूप प्रतिष्ठम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बनावृत्तिर्निद्रा अनुभूतविषया ैराग्याभ्यान्तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तरीयसत्कारासेवितो दृढभूमिः ष्टानुश्रविकविषयवितृष्णस्य वितृष्णस्य वैराग्यम् तत्परम् पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्क विचारानन्दास्मितानुरूपानुगमात्सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानाम् श्रद्धा इतरेषाम् तीव्रसंवेगानामासन्नः मृदुमध्याधिमात्रत्वात्ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयम् सर्वज्ञबीजम् स एष पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च व्याधिस्त्यानसंशयप्रमादालस्याविरतिभ्रान्तिदर्शनालब्ध भूमिकत्वानवस्थितत्वानि तबिक्षेपास्तेन तराया दुखदूर मनस्यांगमेजयत्वश्वासप्रश्वासा विक्षेपसह भुवा हा तत्प्रतिशेधार्थमेकतत्त्वाभ्यासा मै मुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम् प्रच्छर्दनविधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरु पन्नामनसस्थितिनिबन्धनी विशोकावा वीतरागविषयं वा चित्तम् स्वप्ननिद्राज्ञानालम्बनं वा यथाभिमतध्यानाद्वा परमाणु परममहत्त्वास्य वशीकारः क्षीणवृत्तेरभिजातस्येव मणेर् ग्रहीतृग्रहणग्राह्येषु तत्स्थतदञ्जनतासमापत्तिः तत्र शब्दार्थ ज्ञानविकल्पैः सङ्कीर्णा सवितर्कासमापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च चा। सूक्ष्मविषयाव्याख्याताः सूक्ष्मविषयत्वम् चालिङ्गपर्यवसानम् ता एव सबीजः समाधिः निर्विचारवैशारद्येऽध्यात्मप्रसादः ऋतम्भरा तत्र प्रज्ञा श्रुतानुमान प्रज्ञाभ्यामन्य विषया विशेषार्थत्वात तज्जसंस्कारोण्य संस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधान्निर्बीजः समाधिः इति प्रथमः पादः अथ द्वितीयः पादः तपःस्वाध्यायेश्वरप्रणिधानानिक्रियायोगः समाधिभावनार्थः क्लेशतनूकरणार्थश्च अविद्या स्मितारागद्वेषाभिनिवेशः क्लेशाः अविद्याक्षेत्रमुत्तरेषां क्षेत्रमुत्तरेषाम् प्रसुप्ततनुविच्छिन्नोदाराणाम् अनित्या शुचि दुखानात्मसु नित्य शुचि सुखात्मख्यातिर विद्या दृग्दर्शन शक्त्यो रेकात्मते वास्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथारूढोऽभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयास्तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टा जन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः तेह्लादपरितापफलाः पुण्या पुण्यहेतुत्वात् परिणामतापसंस्कारदुःख खैः गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः हेयं दुःखमनागतम् द्रष्टृदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलम् भूतेन्द्रियात्मकम् भोगापवर्गार्थं दृश्यम् विशेषाविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि द्रष्टा दृशिमात्रः प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रति नष्टमप्यनष्टम् तदन्यसाधारणत्वात् स्वस्वामिशक्त्योः स्वरूपोपलब्धिहेतुः संयोगः तस्य हेतुरविद्या संयोगाभावो हानं तदृशेः कैवल्यम् विवेकख्यातिरविप्लवाहानोपायः तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योगाङ्गानुष्ठानादशुद्धिक्षजे ज्ञानदीप्तिराविवेकख्यातेः यमनियमासनप्राणायामप्रत्याहार धारणाध्यानसमाधयोऽष्टावङ्गानि हिंसा सत्यास्ते यब्रह्मचर्या परिग्रहायमाः जातिदेशकालसमयानवच्छिन्नाः सार्वभौमा महाव्रतम् नियमाः वितर्कबाधने प्रतिपक्षभावनम् वितर्काहिंसादयः कृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्याधिमात्रा दुःखाज्ञानानन्तफला इति प्रतिपक्षभावनम् अहिंसाप्रतिष्ठायाम् तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायाम् क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायां सर्वर नोपस्थानम् ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्मकथन्तासम्बोधः शौचात्स्वाङ्गजुगुप्सापरैरसंसर्गः सत्त्वशुद्धौ सौमनस्यैकाग्र्येन्द्रियजयात्मदर्शनयोग्यत्वानि च सन्तोषादनुत्तमः सुखलाभः कायेन्द्रियसिद्धिरशुद्धिक्षयात्तपसः स्वाध्यायादिश्च देवतासम्प्रयोगः समाधिसिद्धिरीश्वरप्रणिधानात् स्थिरसुखमासनम् प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् ततो द्वन्द्वानभिघातः तस्मिन्सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसङ्ख्याभिः परिदृष्टो दीर्घसूक्ष्मः चतुर्थः ततः क्षीयते प्रकाशावरणम् धारणासु च स्वविषया स्वविषयासम्प्रयोगे चित्तस्य स्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः ततः परमावश्यतेन्द्रियाणाम् इति द्वितीयः पादः अथ तृतीयः पादः देशबन्धश्चित्तस्य धारणा तत्र त्ययैकतानता तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः त्रयमेकत्र संयमः तज्जयात्प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयमन्तरङ्गम् पूर्वेभ्यः तदपि बहिरङ्गं निर्बीजस्य व्युत्थाननिरोधसंस्कारयोरभिभवप्रादुर्भावौ निरोधक्षणचित्तान्वयो निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थतैकाग्रतयोः क्षयोदयौ चित्तस्य समाधिपरिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययौ तस्यैकाग्रतापरिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्याताः शान्तोदिता व्यपदेश्य धर्मानुपाती धर्मी क्रमान्यत् त्वं परिणामान्यत्वे हेतुः परिणामत्रयसंयमादतीतानागतज्ञानम् शब्दार्थप्रत्ययानामितरेतराध्यासात् संस्कारस्तत्प्रविभागसंयमात् सर्वभूतरुतज्ञानम् संस्कारसाक्षात्करणात् पूर्वजातिज्ञानम् प्रत्ययस्य परचित्तज्ञानम् कायरूपसंयमात्तद्ग्राह्यशक्तिस्तम्भे चक्षुःप्रकाशासम्प्रयोगेऽन्तर्धानम् सोपक्रमं निरुपक्रमम् च कर्म तत्संयमादपरान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रवृत्या सूक्ष्मव्यवहितविप्रकृष्टज्ञानम् भुवनज्ञानं सूर्ये संयमात् चन्द्रे ताराव्यूहज्ञानम् ध्रुवे तद्गतिज्ञानम् नाभिचक्र े कायव्यूहज्ञानम् कण्ठकूपे क्षुत्पिपासानिवृत्तिः कूर्मनाड्यां स्थैर्यम् मूर्धज्योतिषि सिद्धदर्शनम् प्रातिभाद्वा सर्वम् हृदये चित्तसंवित् सत्त्वपुरुषयोरत्यन्तासङ्कीर्णयोः प्रत्ययाविशेषो भोगः परार्थत्वात् स्वार्थसंयमात्पुरुषज्ञानम् ततः प्रातिभ श्रावणवेदनादर्शा स्वादवार्ता जायन्ते ते समाधावुपसर्गाव्युत्थाने सिद्धयः प्रचारसंवेदनाच्च चित्तस्य परशरीरावेशः उदानजयाज्जलपङ्ककण्टकादिष्वसङ्ग उत्क्रान्तिश्च समानजयाज्वलनम् श्रोत्राकाशयोः सम्बन्धसंयमाद्दिव्यम् श्रोत्रम् कायाकाशयोः सम्बन्धसंयमात् लघुतूलसमापत्तेश्चाकाशगमनम् बहिरकल्पिता वृत्तिः महाविदेहाततः प्रकाशावरणक्षयः स्थूलस्वरूपसूक्ष्मान्मयार्थवत्त्वसंयमाद्भूतजयः ततोऽणिमादिप्रादुर्भावः कायसम्पत्तद्धर्मानभिघातश्च रूपलावण्यबलवज्रसंहननत्वानि कायसम्पत् ग्रहणस्वरूपास्मितान्मयार्थवत्त्वसंयमादिन्द्रियजयः ततो मनोजवित्वं विकरणभावः प्रधानजयश्च त्वपुरुषान्यताख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वम् सर्वज्ञातृत्वम् च तद्वैराग्यादपि दोषबीजक्षये कैवल्यम् स्थान्युपनिमन्त्रणे संगस्मयाकरणं पुनरनिष्टप्रसङ्गात् क्षणतक्रमयोः संयमाद्विवेकजम् ज्ञानम् जातिलक्षणदेशैरन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिपत्तिः तारकम् सर्वविषयम् सर्वथा विषयक्रमम् चेति विवेकजज्ञानम् सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यम् इति तृतीयः पादः अथ चतुर्थः पादः जन्मौषधिमन्त्रतपः समाधिजाः सिद्धयः जात् त्यन्तरपरिणामः प्रकृत्यापूरात् निमित्तमप्रयोजकं प्रकृतीनाम् वर्णभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तान्यस्मितामात्रात् प्रवृत्तिभेदे प्रयोजकम् मेकमनेकेषाम् तत्र ध्यानजमनाशयम् कर्म शुक्लाकृष्णं योगिनस्त्रिविधमितरेषाम् ततस्तद्विपाकानुगुणानामेव अभिव्यक्तिरुवासनानाम् जातिदेशकालव्यवहितानाम् अप्यानन्तरियं स्मृतिसंस्कारयोरेकरूपत्वात् तासामनादित्वञ्चाशिषो नित्यत्वात् हेतुफलाश्रयालम्बनैः तदभावः अतीतानागतम् स्वरूपतोऽस्त्यध्वभेदार्माणाम् ते व्यक्तसूक्ष्मा गुणात्मानः परिणामैकत्वाद्वस्तुतत्त्वम् वस्तुसाम्ये चित्तभेदात्तयोर्विभक्तः पन्थाः न चैकचित्ततन्त्रम् चेद्वस्तुतत्प्रमाणकम् तदा किम् स्यात् तदुपरागापेक्षित्वाच्चित्तस्य वस्तुज्ञाताज्ञातम् सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामात् न तत्स्वाभासम् दृश्यत्वाद् एकसमये चोभयानवधारणम् चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसङ्गः स्मृतिसङ्करश्च चित्तेरप्रतिसङ्क्रमायास्तदाकारापत्तौ स्वबुद्धिसंवेदनम् द्रष्टृदृश्योपरक्तम् चित्तम् सर्वार्थम् तदसङ्ख्येयवासनाभिश्चित्तमपि परार्थं सम्हत्यकारित्वाद। विशेषदर्शिन आत्मभावभावनाविनिवृत्तिः तदा विवेकनिम्नं कैवल्य भारम् चित्तम् तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषाम् क्लेशवदुक्तम् प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेर्धर्ममेधः समाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलापेतस्य ज्ञानस्य अनन्त्या ज्ञेयमल्पम् ततः कृतार्थानां परिणामक्रमसमाप्तिर्गुणानां क्षणप्रतियोगी परिणामापरान्तनिर्ग्राह्यः क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यम् स्वरूपप्रतिष्ठा वा चितिशक्तिरिति इति चतुर्थः पादः इति प्रणीतं योगदर्शनम् ॐ